स्वामिनारायणाय नमः साक्षादक्षरपुरुषोत्तमाय नमः परमात्मने नमः परब्रह्मणे नमः भगवते नमः पुरुषोत्तमाय नमः अक्षरधामवासाय नमः दिव्यसुन्दरविग्रहाय नमः साकाराय नमः द्विभुजाय नमः अनादये नमः सेविताय नमः दिव्यासनोपविष्टाय नमः अनंतमुक्तपूजिताय नमः सर्वकरणशक्ताय नमः समर्थाय नमः भक्तिनन्दनाय नमः दिव्यजन्मने नमः महाराजाय नमः दिव्यकर्मणे नमः महामतये नमः नारायणाय नमः घनश्यामाय नमः नीलकण्ठाय नमः तपःप्रियाय नमः अनासक्ताय नमः तपस्विने नमः अलिप्ताय नमः भक्तवत्सलाय नमः नैकमोक्षार्थयात्राय नमः सर्वात्मने नमः दिव्यताप्रदाय नमः स्वेच्छाधृतावताराय नमः सर्वावतारकारणाय नमः ईश्वरेशाय नमः स्वयं सिद्धाय नमः भक्तसङ्कल्पपूरकाय नमः सन्तिर्णसरयुवारये नमः हिमगिरिवनप्रियाय नमः कुल्हाश्रमवासिने नमः पवित्रीकृतमानसाय नमः साक्षराय नमः सहजानन्दाय नमः सर्वानन्दप्रदाय नमः प्रभवे नमः प्रणीतदिव्यसत्सङ्गाय नमः हरिकृष्णाय नमः सुखाश्रयाय नमः सर्वज्ञाय नमः सर्वकर्त्रे नमः सर्वभर्त्रे नमः नियामकाय नमः सदा सर्वसमुत्कृष्टाय नमः शाश्वतशान्तिदायकाय नमः धर्मसुताय नमः सदाचारिणे नमः सदाचारप्रवर्तकाय नमः सधर्मभक्तिसङ्गोप्त्रे नमः दुराचारविदारकाय नमः दयालवे नमः कोमलात्मने नमः परदुःखासहाय नमः वृदवे नमः सन्त्यक्त सर्वथाहिंसाय नमः हिंसावर्जितयागकृते नमः सकल वेद विद्याय नमः वेद सत्यार्थ बोधकाय नमः वेद वेदज्ञाय नमः वेद साराय नमः वैदिक धर्म रक्षकाय नमः दिव्य चेष्टा चरित्राय नमः सर्व कारण कारणाय नमः अन्तर्यामिणे नमः सदा दिव्याय नमः ब्रह्माधीशाय नमः परात्पराय नमः दर्शिताक्षरभेदाय नमः जीवेशभेददर्शकाय नमः मायानियामकाय नमः पञ्चतत्त्व प्रकाशकाय नमः सर्वकल्याणकारिणे नमः सर्वकर्मफलप्रदाय नमः सकलचेतनोपास्याय नमः शुद्धोपासनबोधकाय नमः अक्षराधिपतये नमः शुद्धाय नमः शुद्धभक्तिप्रवर्तकाय नमः स्वामिनारायण इत्याख्यदिव्यमन्त्रप्रदायकाय नमः स्वप्रतिमाप्रतिष्ठाकृते नमः स्वसम्प्रदायकारकाय नमः प्रस्थापितस्वसिद्धान्ताय नमः ब्रह्मज्ञानप्रकाशकाय नमः गुणातितोक्तमाहात्म्याय नमः अक्षरात्मैक्यप्रबोधकाय नमः मूलाक्षरगुणातीतस्वरूपपरिचायकाय नमः भक्तिलभ्याय नमः कृपासाध्याय नमः भक्तदोषनिवारकाय नमः शास्त्री स्थापितस्य स मूर्तये नमः अलौकिकाय नमः प्राकट्याय नमः संस्थिताय नमः समाधिकारकाय नमः निखिलपापनाशकाय नमः सर्वतन्त्रस्वतन्त्राय नमः मायिकगुणवर्जिताय नमः दिव्यानन्तगुणाय नमः अनन्तनाम्ने नमः अक्षरपुरुषोत्तममहाराजाय नमः गुणातीतानन्दस्वामी महाराजाय नमः भगतजी महाराजाय नमः शास्त्रीजी महाराजाय नमः योगीजी महाराजाय नमः प्रमुखस्वामी महाराजाय नमः महन्तस्वामी महाराजाय नमो